शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम्
मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास
गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति
शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम्
मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास
वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शंकर
शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम्
मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु
गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल
गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास गुरु कामादिखलदल गञ्जनम्